श्रीमद्भागवतं चतुर्थस्कन्धः अथ द्वादशोऽध्यायः 46 श्लोकः। शुद्वैदच्छ्रद्धया भीक्ष्णम् अच्युतप्रियचेष्टितं भवेद्भक्तिर्भगवती यया स्यात् क्लेशसंक्षयः। महत्त्वमिच्छतां तीर्थं श्रोतोशीलादयो गुणाः यत्र तेजस्तदिक्षूणा मानो यत्र मनस्विनां प्रयतः कीर्तयेत् प्रातः समवायेद्विजन्मनां सायं च पुण्यश्लोकस्य ध्रुवश्च चरितं महत् पौर्णमास्यां शिनीवाल्यां द्वादश्यां श्रवणोदवा दिनक्षये व्यतीपाते सङ्क्रमेर्गतिनेऽपि वा श्रावये श्रद्धदानानां तीर्थपादपदाश्रयः नेचं सदात्रमाना आत्मानं सन्तुष्ट इति सिद्ध्यति ज्ञानम् अज्ञाततत्त्वाय यो तत्यात् सद्वदेमृतं कृपालो दीननादस्य देवस्तस्यानुग्रहणते इदं मया देविहितं कुरुत्वक ध्रुवश्च विज्ञातविशुद्धकर्मणः हित्वार्भक क्रीटनगानी माधुको गृहं च विष्णुं शरणं योजकाम। इति श्रीमद्भागवतमहापुराणे चतुर्थस्कन्धे ध्रुवचरित्रं नाम द्वादशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।